श्रीऋणहर्ता गणेशस्तोत्रम्। ॐ अस्य श्रीऋणविमोचनमहागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचनमहागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचनमहागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचनमहागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचनमहागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचनमहागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचनमहागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचनमहागणपतिर्देवता अनुष्टुप् छन्दः
ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे
महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये
शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं
नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं
पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ अस्य श्रीऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुभ छन्दः ऋणविमोचन महागणपतिप्रीत्यर्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतद् ऋणहरं स्तोत्रं
त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्।